ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। कारकप्रकरणे तृतीया विभक्तेः अभ्यासं वयं कुर्वन्तः स्मः। तत्र कर्ता इत्यस्य कः अर्थः, करणम् इति किं, तस्मिन् विषये दृष्टम् अस्माभिः। स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञा लब्धा। करणम् इत्युक्ते किम् इति चेत् साधकतमं करणम्। कर्तृकरणयोः का विभक्ति भवति तस्मिन् विषये निर्णयार्थम् एकं सूत्रम् अधीतं। कर्तृकरणयोस्तृतीया। यदि कर्ता अनभिहितः अस्ति तदा तत्कर्तृपदस्य तृतीया विभक्ति भवति। यदा सः अभिहितः तदा तस्य प्रथमा एव। ततः एकं सूत्रम् आसीत्, दिवः कर्म च। अनेन सूत्रेण यत् क्रियासिद्धौ प्रकृष्ट उपकारकं तेन करणत्वम् अपि भवति, किन्तु दिव अनेन धातुना सह कर्मसंज्ञा अपि अस्य भवति। उदाहरणम् अस्माभिः पठितम् आसीत्, सः अक्षान् अथवा अक्षैः दिव्यति इति उभयता वाक्यम् अस्माभिः साधितं। ततः अनन्तरम् एकं वार्तिकम् अस्माभिः पठितं। वार्तिकम् आसीत्, प्रकृत्यादिभ्यः उपसंख्यानम्। यदि नेचर अथवा प्रकृति दर्श्यते तदा तस्मिन् शब्दे तृतीया विभक्ति उपयुज्यते। प्रकृत्या चारुः अस्ति, प्रकृत्या साधुः अस्ति इति। दुग्धं प्रकृत्या मधुरं, स्वभावेन एव मधुरं, तर्हि प्रकृति इत्यस्मिन् शब्दे तृतीया विभक्ति। तस्मिन् प्रकृत्यादिगणे बहवः शब्दाः सन्ति। तत्र उदाहरणानि अस्माभिः पठितानि। प्रायेण याज्ञिकः अथवा गोत्रेण गार्ग्यः इति। अग्रिमं सूत्रं पठितम्, अपवर्गे तृतीया। अपवर्ग नाम फलप्राप्ति। यदि फलप्राप्तिः भवति तदा काल तथा मार्गयोगे तृतीया विभक्तिः भवति। उदाहरणम् अस्माभिः अधीतम् आसीत्, दिवसेन अध्यायः कण्ठस्थीकृतः, एकेन दिवसेन इति तृतीयान्तरूपं तत्र साधितम्। एतत्तु कालवाचक शब्दः, दिवसः कालवाचक शब्दः। अध्वनः नाम मार्गवाचक यदि शब्दः भवति, उदाहरणार्थम् अस्माभिः क्रोश शब्द, क्रोशेन अध्यायः अधीतः, मार्गवाचक कालवाचक शब्दे सप्तमी तृतीया विभक्ति भवति इति तस्य अभिप्रायः। किन्तु कदा, यदा क्रियासिद्धिः भवति तदा एव। यदा क्रियासिद्धिः न भवति, दिवसेन अध्यायः अधीतः इति वाक्यम् असाधु। यदि फलप्राप्तिः न भवति चेत् तत्र किं कर्तव्यं, द्वितीया एव। दिवसम् अध्यायं पठति अथवा दिवसम् अध्यायः पठितः इति वाक्यं कर्तुं शक्यते। अपवर्गे तृतीया इत्यस्य अपि अर्थः अस्माभिः पठितः। ततः अनन्तरम् अन्तिमं सूत्रम् अस्माभिः गतकक्षायां पठितम् आसीत्, सहयुक्ते अप्रधाने। अप्रधाने कर्तरि तृतीया विभक्तिः भवति। कदा, यदा तेन साकं सह इति शब्दः, साकं, सार्धं, समम् इति शब्दाः आगच्छन्ति चेत्। सरलमासीत्, पुत्रेण सह पिता आगतः। अस्मिन् वाक्ये कर्तृद्वयम् अस्ति। पिता अपि कर्ता, पुत्र अपि आगच्छति इति कृत्वा आगमनक्रियायाः सः अपि कर्ता। किन्तु आगतः इति क्रियापदेन पिता उक्तः अस्ति, तस्मात् तस्य प्रथमा विभक्ति कृता। किन्तु यः अनुक्तः वर्तते तस्य किं करणीयम् इति चेत् सहयुक्ते अप्रधाने इति सूत्रं वदति। यदि
अप्रधानः नाम गौणकर्ता वर्तते चेत् तेन तृतीया विभक्ति कर्तव्या इति। एतत् सर्वं स्पष्टं। अधुना अग्रिमं सूत्रं प्रति गच्छामः। सः युक्ते अप्रधाने इति सूत्रम् अधीतमासीत् विना तद्योगं। यदि तत्र एकं पङ्क्ति अपि अस्माभिः अधीता, यदि सः साकं सार्धं समम् इति शब्दः इति पदं वाक्ये न प्रयुज्यते तदापि तृतीया विभक्ति कर्तुं शक्या। पुत्रेण पिता आगच्छति इति अपि वाक्य साधु, रामेण सीता गच्छति इति अपि वाक्यं यद्वर्तते तत् साधु एव। अग्रिमं सूत्रम् अधुना। एनाङ्गविकारः इति सूत्रम्। येनाङ्गविकारः एन अङ्गविकारः। अस्मिन् सूत्रे अपि कर्तृकरणयोस्तृतीया इत्यस्मात् सूत्रात् तृतीया इति पदम् अनुवर्तते। यदि सूत्रार्थः क्रियते तदा सूत्रार्थे तृतीया स्यात् इति पदं तत्र आनीयते। तत् पदं कस्मात् सूत्रात् आनीयते चेत् कर्तृकरणयोस्तृतीया इत्यस्मात् तृतीया इति पदम् अत्र आनीयते। अस्तु, एनाङ्गविकारः नाम किम् इति चेत् येन अङ्गेन, कीदृशेन अङ्गेन, विकृतेन अङ्गेन, विकृतम् इति तस्य विशेषणं कुर्मः। येन विकृतेन अङ्गेन अङ्गिनः विकारः लक्ष्यते। कस्य विकारः? यः अङ्गी भवति, यः शरीरी भवति, शरीरिणः इति वक्तुं शक्यते, पुरुषस्य इति वक्तुं शक्यते। येन विकृतेन अङ्गेन पुरुषस्य विकारः लक्ष्यते, ततः तृतीया विभक्तिः भवति। सरलमस्ति। अत्र यदि कस्यचित् पुरुषस्य अङ्गे विकारः अस्ति किन्तु लक्षणीयः स पुरुषः अस्ति चेत् तदा तस्य पुरुषस्य तृतीया विभक्ति कर्तव्या इति अर्थः। अङ्गस्य न, पुरुषस्य। उदाहरणं किम्? अक्ष्णा कानः। कानः कः अस्ति? पुरुषः अस्ति। कः विकारः, कस्मिन् अङ्गे विकारः अस्ति इति चेत् अक्ष्णा। नयनेन काणः। काणत्व विकार विशिष्टः पुरुषः अत्र निर्दिश्यते। कस्मिन् अङ्गे विकारः अस्ति चेत् अक्ष्णा इति वक्तुं शक्यते। पादेन खञ्जः। पादेन खञ्जः। खञ्जः कः? खञ्जत्व विकारः वर्तते। कस्मिन् विद्यते सः विकारः? पुरुषे विद्यते। तस्मिन् योगे यदि सः पुरुषः लक्ष्यते तदा यस्मिन् अङ्गे विकारः तत्र तृतीया, पादेन खञ्जः इति। इतोपि उदाहरणानि वक्तुं शक्यन्ते वा? वदन्तु, यदि वक्तुं शक्यन्ते चेत् वदन्तु, नो चेत् अहं वदिष्यामि। एकैकम् उदाहरणं। वाण्या मुखः। समीचीनं। म्हणजे वाण्या वा जिव्हाया म्हणायचं आपण? वाण्या एव वक्तुं, वाचा। वाण्या वाचया मुखः। वाण्या मुखः अथवा वाण्या समीचीनं। दीर्घ इकारान्त खलु? आम्। इतोपि Can we say padena panguhu? Or is that incorrect? समीचीनम्। आमाम्। पादाभ्यां पङ्गुः अथवा पादेन। Padabhyam. Okay. उभयत्र। क्षम्यताम्। शकुन्याः एकनेत्रेण अन्धः। शकुनिः इति ह्रस्व इकारान्त शब्दः स्यात्। शकुनिः एकनेत्रेण अन्धः। आम्, एकेन नेत्रेण अन्धः। समीचीनम्। कर्णेन how do you say deaf? बधिरः। बधिरः।
कर्णेन बधिरः. But can this apply to other beings also, like the creatures and animals, or only for Purusha? आमां, यदि एनिमल् नाम पशुः निर्दिश्यते चेत् तस्यापि अङ्गविकारे तृतीया एव. क्रोधेन दुर्वासः. Can we say that? तद् भाववाचकशब्दः भवति. सः अङ्गविकारः नास्ति खलु. अङ्गविकारः नास्ति. तत् भाववाचक तृतीया भवति. क्रोधेन स्नेहेन पालयति, माता स्नेहेन पालयति, पिता क्रोधेन ताडयति. तत् क्रोधेन स्नेहेन कामेन तत्तु भाववाचक शब्दः. तस्मिन् योगे तृतीया भवति. तत् साधु एव, किन्तु अनेन सूत्रेण न. अस्तु, समीचीनानि उदाहरणानि. अग्रे सरामः. अंगहीन ओनली ना बुद्धेन भी बोल सकते क्या? हाँ? बुद्धेन बुद्धि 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 बुद्ध्या विकलः इति वक्तुं शक्यते. बुद्धि इति रस्वैकारान्त शब्द. तस्य मतिना बुद्धिना अथवा मत्या बुद्ध्या मत्येन मंद. मत्या मन्दः अथवा मति मन्दः. उभयता प्रयोगः भवति. मति इति शब्दः रस्वैकारान्ते इति कृत्वा तस्य उभयलिङ्गं नाम मत्या मंद. तस्य रूपद्वयं भवति. मतिना तथा मत्या इति. मत्या विकलः इति मराठी भाषायां तस्य प्रयोगः भवति. मतिमंद. मतिमन्द. अस्तु. मंदा. तत्र एका पङ्क्तिः अस्ति. अक्षिसम्बन्धिकानत्व विशिष्टः इति अर्थः. अक्षि सम्बन्धी यः कानत्व नाम्ना विकारः वर्तते, यथा पादेन खञ्जः. पादसम्बन्धी खञ्जत्व विशिष्टः पुरुषः यदि निर्दिश्यते तदा तृतीया कर्तव्या. यदि केवल अङ्गविकारः दर्शनीयः किन्तु पुरुषः न दर्शनीय तदा प्रथमा एव. उदाहरणार्थं नेत्र काणः. नेत्रं काणं. नेत्रं नपुंसकलिङ्गं, क्षम्यतां. नेत्रं काणं. पादः खञ्जः. साक्षात् यदि अंगे अंगमेव दर्शनीयं तदा तु प्रथमा. यदि तेन विकारेण पुरुषः लक्ष्यते तदा तृतीया भवति. तत्र किञ्चित् भेदः. यदि अंगविकारः एवमेव उच्यते चेत् अक्षि काणम् इति उदाहरणं प्रदिश्यते. एतत् अवगतं वा? यदि इन्द्रियं वदन्तु. वदतु वदतु. यदि इन्द्रियं लक्ष्यते तदा प्रथमा कर्तव्या. नेत्रम् अन्धम्. अन्धं नेत्रम् इति उच्यते खलु विशेषणं तत्र. अथवा पादः खञ्जः पादः इति. यदि पुरुषः निर्दिश्यते तदा एव तृतीया कर्तव्या इति नियमः. अस्तु, अग्रे सरामः. सरलमासीत् इति सूत्रं. क्षम्यतां. Sometime when we talk to someone and even though he or she can listen but pretend like they don't listen to you, so at that time how can we take it? तस्मिन् विषये अस्माभिः चिन्तनीयम्. चिन्तनीयम्. But it is तत्र अङ्गविकार दुर्लक्षणेन vikar nasti na. It is not that that person is doing it on purpose because they don't want to listen to you or they're trying to ignore you or something. So it's not a vikara. It is not vikar. No, I don't know. It's not vikar, but still they don't like देखा तो अनदेखा करते हैं, सुना तो अनसुना करते हैं. तो खाने के लिए तो ऐसा ही लगता है कि वो इसे सुना ही नहीं पड़ता है. तो उस वक्त यदि हम कुछ वाक्य में प्रयोग करना चाहते हैं तो कैसे करेंगे? अच्छा, she wants a sentence. How to create the sentence? Structure of that sentence. Again, it's in Sanskrit.
ये वाला जो कर्तृ विवक्षा है ना, ये बहुत अच्छा पॉइंट है। जहां जहां वक्ता की इच्छा है कि इसको बधिरत्व, अभी वह सुन नहीं रहा है ना, तो इसमें यदि मुझे विकार दिखाना है तो मैं उसकी तृतीया कर दूंगा। सह पुरुषः कर्णेन बधिरः यदि सः श्रोतुं न इच्छति, यदि अहं तस्य विकारं दर्शयितुम् इच्छामि चेत् अहं तृतीयां करिष्यामि, सः कर्णेन बधिरः इति। So we can say like that, right? We It doesn't bother. we can make a sentence like. Okay, got it. So now I have a question. हाँ जी. So if we can do that, because initially I understood it as if there is a vikara, right? Now this is, we know it's not a vikara, but we are giving it a vikara because that person is ignoring us. We are saying this person is deaf because, not because they're actually deaf, but because they are ignoring us or not listening to us or whatever reason. So as somebody who is responsible, like you said, kartru vivaksha, so I make a decision that I'm going to call that person Badhira. But that person actually is not Badhira, right? So how does that lead to miscommunication if I am making a statement about somebody, like you say something to me and I ignore completely and you say she's Badhira. So how does that lead? Like, generally we make that kind of sentence, right? But you know, there is a famous statement, प्रयोग मंत्रैः निवारणीयाः वैयाकरण पिशाचाः. Now this is a particular rule, venanga vikara. Now Vaiyakarana will say, if there is a anga vikara, then only you can do tritiya vibhakti. To remove that kind of Vaiyakarana pishacha, we have to give some prayogas which come under some literature, right? तो ऐसा कुछ उदाहरण हमें देखना चाहिए, मुझे देखना पड़ेगा. अभी मैंने ऐसा आपको बताया, तो मैं ऐसा उदाहरण देख के लाऊंगा जहां अंग विकार तो नहीं है, लेकिन कुछ आक्षेप करके अंग विकार किया है. अभी फिलहाल तो मुझे याद नहीं आ रहा. Definitely. Thank you. आप सभी आप वैयाकरण पिशाच हो गए हो, तो आपको आपका निवारण मुझे प्रयोग मंत्रों के द्वारा करना पड़ेगा. कुछ तो उदाहरण मुझे देखना पड़ेगा. नहीं महोदय, यहाँ पर एक्सक्लूसिवली अंग विकार अगर हम कहा गया है, तो बुद्धि विकार यहाँ पर आ ही नहीं रहा है. अंग विकार इज डिफरेंट. शरीर विकार, अंग विकार, देह विकार is different than your concentration. If you are not giving attention to me, this is not a anga vikar. This is his wish. He don't wish to listen you, or he wish to listen you. Okay. So there is no any kind of anga vikara. So that thing is not applicable for this sutra. Correct. That's how we were saying in beginning. Literally. No, totally means this is not applicable with this sutra. This sutra says only anga vikara, exclusively anga vikara, deha, which is related to body, which is not related with the concentration inside. Okay. Inner. Correct. That's how I told. I have to find out some prayoga. If I find out, then I will make a firm statement that even we can make a sentence when there is no vikar. Okay. So you have to wait and you have to remind me again regarding the same. Okay. In English, we tell lending deaf ear. जी. Lending deaf ear. Correct. Okay. For typing. For not listening. For not listening. Mahodaya, Shamyatam, in Orissa, there is a title Behara. Lehera. There is a title Behara. What does that mean? Yes, no, Bahira. Bahira. It is Marathi Shabda again. Bahira. In Oriya title is Bahira. Yeah. Title is Bahira. It is again Marathi Shabda. We mostly use that.
बहिरा आहे म्हणून. ओके, व्हॉटएव्हर. नाउ नेक्स्ट सूत्रम इज दुर्लक्षत्वेन बधिरः असं होऊ शकेल. Now we'll think about that. If there is no anga vikara, we have to think about anga vikara. If it is not anga, whether that is tritiya or something else, I will find out regarding the same. इत्थं भूतलक्षणे इत्यस्मिन् सूत्रेण इत्यनेन सूत्रेण कर्तुं शक्यते इति चिन्तयामि. चिन्तयामः. अग्रिमं सूत्रम् अस्ति इत्थं भूतलक्षणे इति. इत्थं भूतलक्षणे सूत्रार्थं प्रति गच्छामः. अत्रापि तृतीया इति पदम् अनुवर्तते. कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात्. सरलं वर्तते इति अपि. इफ यू वांट टू show something through attributes or marks, so for example I want to show tapas vyakti, sah tapasah asti, तस्य तापसत्वे किमपि चिह्नं वर्तते वा, किमपि लक्ष्म चिह्नं लक्ष्म वर्तते वा, तद् ज्ञातव्यं. यदि तत्र लक्ष्म अथवा चिह्नं वर्तते, तेन चिह्नेन सह तापसः दर्शयितुं शक्यते. उदाहरणं किं? जटाभिः तापसः अथवा जटाभिः यतिः इति प्रसिद्धम् उदाहरणं. सः यतिः अस्ति. कस्मात् ज्ञातं? केन चिह्नेन ज्ञातम् इति चेत् सः जटां धरति. जटाभिः यतिः इति. That method here indicates his tapasatva, yatitva. So ittham bhuta lakshanam means what? If there is some sign which shows his tapasatva or something else, that gets tritiya vibhakti by this sutra. तदेव अत्र पुनः प्रतिपादितं. जटा ज्ञाप्य तापसत्व विशिष्टः पुरुषः इति अर्थः. अन्यत् एकम् उदाहरणं. सः पारिव्राजकम् इति अथवा सन्यासी इति अथवा द्विजः इति वक्तुं शक्यते. सः द्विजः. कस्मात् ज्ञातं सः द्विजः इति? तस्य कृते किं चिह्नं, किं लक्ष्मं किम् इति चेत् शिखया द्विजः. यदि तस्य शिरसि शिखा वर्तते चेत् तया शिखया ज्ञातुं शक्यते सः ब्राह्मणः, सः द्विजः इति. सः उपाध्यायः वर्तते. कस्मात् ज्ञातं? शिष्येन अथवा शिष्यैः. बहुवचनं कर्तव्यम्. एकेन शिष्येन उपाध्यायः इति अपि वक्तुं शक्यते. यदि तस्य एकः एव शिष्यः वर्तते चेत् बहुवचनं कर्तव्यं. वचने किमर्थं दरिद्रता? शिष्यैः उपाध्यायः इति अर्थः. सरलं वर्तते एतत् सूत्रम्. अधुना सः विकलः अस्ति. अत्र तत् बुद्ध्या विकलः अत्र आनेतुं शक्यते. सः पुरुषः विकलः अस्ति. लक्षणं किं? किं चिह्नं तस्य? बुद्धिना विकलः, मत्या विकलः इति. इतोपि किम् उदाहरणम् आसीत्? यज्ञोपवीतेन द्विजः. द्विजः इति वक्तव्यं. कस्मात्? ब्राह्मणः इति उच्यते चेत् तत्र क्षत्रियः नास्ति वा? क्षत्रियः अपि उपवीतं धरति. इवन् वैश्यः अपि उपनेत्रं धरति इति कृत्वा यः उपनेत्रं धरति सः द्विजः इति कथ्यते. द्विजः नाम द्वेधा अथवा द्विवारं जन्म यस्य सः ब्राह्मणः अपि भवितुमर्हति. तद् यज्ञोपवीत. मया किम् उक्तम्? उपनेत्रम्. उपवीतं मया उक्तं खलु. उपवीतम्. उपनेत्रं. क्षम्यतां. यज्ञोपवीत. आम् आम्, यज्ञोपवीतं. वाग्दोषः. क्षम्यताम्. अस्तु, बहूनि उदाहरणानि भवन्ति. लाइक जीर्णवस्त्रेण दरिद्रः. हाँ, जीर्णेन वस्त्रेण दरिद्रः. सः दरिद्रः केन लक्षणेन ज्ञातं? यतो हि सः जीर्णं वस्त्रं धरति इति कृत्वा सः दरिद्रः.
इतोपि उदाहरणानि भवन्तः रचयन्तु. भगवा रंगाला काय म्हणतात? केसरी. केसरी, केसर वर्ण वस्त्रेण काषाय इति तत्र एकः काषाय वस्त्रेण सन्यासी इति दीर्घः. सन्यासी शब्दः. दीर्घ सन्यासी, काषाय वस्त्रेण सन्यासी इति वाक्यं. साधु. बहूनि वाक्यानि रचयितुं शक्यन्ते अधुना, यदि लक्षणेन कश्चन लक्षणः अथवा लक्ष्यपुरुषः निर्दिश्यते चेत्. अस्तु, सूत्रद्वयम् अधीतं. तृतीयम् एकं सूत्रमस्ति, संज्ञोऽन्यतरस्यां कर्मणि. तत्र किञ्चित् विशिष्टः धातुः वर्तते, ज्ञा, जानाति, जानीते इति. यदि जानाति इति धातुः, तस्य अर्थं दर्शयामि. संपूर्वस्य जानातेः कर्मणि तृतीया वा स्यात्. संजानीते, जानाति इति धातुः उपयुज्यते, संपूर्वक जानाति इति धातुः उपयुज्यते. तदा टू डिनोट दैट कर्म, कर्मणि तृतीया विभक्ति भवति. कम संजानाति, देयर शुड बी सम. फॉर एग्जांपल, पुत्रः संजानाति, he knows, or son knows. What he knows? He knows his mother. Let's take जननी शब्द. सः पुत्रः जननीं संजानीते इति वाक्यं. पुत्रः जननीम् अथवा मातरं संजानीते. So जननी शब्द is कर्मवाच्य. It is karma. Correct? So along with samjanite shabda, even karma padam is going to get tritiya vibhakti vikalpena. Optionally it is going to get tritiya vibhakti. So whatever was karma padam, it is going to changed into tritiya optionally. So make it into tritiya. How it will be happen? Putraha जननी शब्दस्य तृतीया भवति. किं भवति? जनन्या. जनन्या संजानीते. आम्. तो वाक्यद्वयं भवितुम् अर्हति. यदि तत्र संजानीते इति शब्द उपयुज्यते, विकल्पेन तत्र तृतीया अपि भवति. यदि तृतीया न करणीया, तदा कर्मणि इत्यस्य द्वितीया, कर्मपदस्य द्वितीया भवति. वाक्यद्वयम्. पित्रा अथवा पितरं संजानीते. पुत्रः पितरं संजानीते इति कर्मणि द्वितीया, पित्रा संजानीते इति करणे तृतीया. कर्मणि इति पदस्य तृतीया कृत्वा, तृतीयां कृत्वा तत्र पित्रा इति जनकेन संजानीते, पुत्रः जनकं संजानीते इति वाक्यद्वयम्. तथैव माता अथवा पुत्रः मातरं संजानीते इति अपि साधु, पुत्रः मात्रा संजानीते इति अपि साधु. एतत्तु विशिष्टप्रयोगः. यदा यदा जानाति इत्यनेन सह सम उपसर्गपूर्वकं यदि जानीते इति क्रियापदमस्ति चेदेव तत्र द्वितीया अथवा तृतीया कर्तुं शक्या इति अर्थः. एकं वाक्यं कुर्वन्तु. शुण्डेन गजः जानीते. एतत् चलति वा? तस्य अर्थः कः? शुण्डेन गजः जानीते. न अर्थः कः? मराठी भाषायां वदतु. मराठ्यां सोंडेने हत्ती ओळखला जातो, ओळखता येतो. No, here you made ittambhut lakshane. In that case, that example would be useful. Shunda becomes lakshanam to identify gaja. Okay. Correct. Here sampurvaka janite, he knows. Here gaja doesn't know whether.
ऐसा हम बाकी लोग उनको पहचानते हैं, यार यदि उसको शुंड है, मतलब क्या बोलते हैं उसको, अस्थि, ट्रंक है, हाँ वो गज है करके। लेकिन यहाँ पुत्रः संजानीते, पुत्र सन नोज हिज फादर और हिज, Knows. so there should be particular person, he should know something. चोरगा सैनिकेन संजानते। सैनिकों संज हाँ, अभी बहुत सारे चोर, अभी आपका अभिप्राय क्या होगा, मैं मतलब इमेजिन कर रहा हूँ, पता नहीं आपका अभिप्राय क्या था। तो चोर को पता है सैनिक कौन है, तो चोरः सैनिकं संजानीते, चोरः सैनिकेन संजानीते, उभयता वाक्यं साधु। तस्य मीनिंग अर्थः कः, he knows that चोर knows सैनिकस्, right? अर्जुनः कृष्णेन संजानीते। हाँ, अर्जुनः कृष्णं संजानीते, अर्जुनः कृष्णेन संजानीते इति वाक्यं साधु। अर्जुन knows Krishna, that is the simple meaning. Vakyam is very simple, but there if we use a little bit confusion happens, but yeah, meaning is same. Matra janite, Krishnena janite अथवा कृष्णं जानीते, both have same meaning. Like in the reference of Mahabharata, Hmm. Krishna was saying to Yudhishthira कि आप धृतराष्ट्र को जानते हैं कि धृतराष्ट्र कैसे है। जब वो भीम को बुलाते हैं तो उस वक्त कृष्ण पांडवों से कहते हैं, तो वो संजाते हैं, संजानीते में ले सकते हैं। कैन वी अभी वाक्य कैसा है आप उसके ऊपर डिपेंड करता है। यदि कृष्ण ने युधिष्ठिर से कहा कि आप धृतराष्ट्र को जानते हैं। अच्छा, युधिष्ठिर आप, ओ युधिष्ठिर आप धृतराष्ट्र को जानते हैं, यदि ऐसा क्वेश्चन मार्क भी बनाना है तो वाक्य बन सकता है, हे युधिष्ठिर भवान धृतराष्ट्रं संजानीते अथवा धृतराष्ट्रेण संजानीते इति वाक्यं कर्तुं शक्यते। ठीक है, इसके भी वाक्य बनाओ, प्रैक्टिस करते हैं हम, यदि उसमें कुछ डाउट्स आते हैं तो हम डिस्कस करेंगे, है ना जी। सर मेरा एक क्वेश्चन है सर, तो ये फॉर्म हमेशा संजानीते ही रहेगा? आम संजानीते, ये डिपेंड करता है वचन पे। यदि सह यूज करना है तो संजानीते, बहुवचन में उसका आत्मनेपद जैसे संजानन्ते इति बहुवचन हो जाएगा। मध्यम पुरुष उत्तम पुरुष सभी में हो सकता है ना? हाँ, सभी वाक्य 9 फॉर्म्स हो सकते हैं। जी। ओके, हर एक लकार में भी यूज कर सकते हो आप। ओके जी, ठीक है। अगला वाला है हेतौ, सरलम अस्ति एतदपि, टू शो सम कॉज, राइट। हेत्वर्थे तृतीया भवति, हेतु नाम किं, कारणं, कॉज इति अर्थः। उदाहरणं किं, सः तत्र वसति, तत्र किमर्थं वसति, व्हाट इज द रीजन, व्हाट इज द कॉज बिहाइंड लिविंग देयर or that place. अध्ययनेन सः वसति, सः गुरुकुले वसति, सः गुरुकुले अध्ययनेन वसति, so अध्ययन becomes cause to stay there. To show cause we use तृतीया विभक्ति, सरलम् अस्ति हेतौ इति। दण्डेन घटः, कुम्भकारः घटं निर्माति, अथवा साक्षात् घटः इति पदं कथं घटः निर्मितः इति चेत् दण्डेन घटः, दण्ड becomes cause for that घट। जी बोलिए, कुछ पूछना था आपको। चक्रेण घट, चक्रेण घटः, दण्डेन घटः, चक्रेण घटः, मृत्तिकया मृत्तिकेन घटः, हाँ मृत्तिकया, हाँ सॉरी, मृत्तिकया घटः, समीचीनं। Sorry, Avinash, I don't understand that sentence. Dandena ghataha. What is dandena ghata? Danda means like a stick, I thought. So while making pot, even danda, that is what
is helpful. Huh? To wheel, chakram to be. To move the chakra. To move the chakra. All becomes, To be rotated. The potter's wheel. they become cause. Even Gardhaba, they become nimitta karanam, right? Ah. Gardhava, that chakram becomes nimitta. Nimitta in the sense it becomes cause. अग्नि अपि हाँ, अग्नि भर्जन कारण आवश्यक है, वो सारा का सारा यहाँ आप दिखा सकते हो। अग्निना घटः, दंडेन घटः, तेन घटः, मृत्तिकया। Wait, danda is used to make ghata? I thought just the wheel is used and the hand is used. तो नो भगिनी, प्रथमं तु चक्रं काय गत्या दातुं तत्र चक्रं भवति, तदा तस्य भ्रमणार्थं दण्डस्य आवश्यकता भवति। भवद्भिः न दृष्टं वा, यदा यदा घटः निर्मीयते तदा वो चक्र फिरता रहना चाहिए ना, उसको गति देने के लिए दंड का यूज करते हैं। तो घुमाने के लिए चक्र को दंड से गति नहीं देता कुंभकार, तब तक वो मिट्टी का पिंड है उसको आकार नहीं दे सकता, आकार नहीं दे पाते ना वो, इसलिए वो भी कॉज बन जाता है, दंड भी कॉज बन जाता है कि नहीं? What did she say? I didn't understand. What did she say? So to move the potter's wheel, he will use the potter's wheel to make the ghatam, right? Now, how will he move the potter's wheel? He needs a dandam to move that wheel. That's what Nandini ji said? Yes. We So show there- it in our village. जितनी उसकी गति बढ़ती है उतना अच्छा आकार निर्माण होता है। जी, I think they don't show it in the movies. So in the movies, we always see that they make it To with the making- hand. That's why. इसका बहुत मेकिंग पॉट वो चक्र की गति बहुत इम्पोर्टेंट होती है जी, और ये चक्र को गति देने के लिए कुंभकार वो दंड का यूज करता है। इसका पहले दंड से बिल्कुल जल्दी से घुमाता है तो वो चक्र को गति प्राप्त होती है, और जैसे गति प्राप्त होती है वैसे वो आकार देने की शुरुआत करता है। ठीक है, इसका विचार आपको यदि विस्तार से देखना है, न्याय शास्त्र को पढ़िएगा। न्याय शास्त्र में दोनों कॉज वो डिस्कस करते हैं ना, समवाय कारण, असमवाय कारण वगैरह वगैरह। तो वहाँ घट समवाय कारण है, असमवाय कारण है, निमित्त कारण है, क्या क्या है करके बहुत सारा बड़ा बड़ा डिस्कशन होता है वहाँ, है ना। उसके बारे में भी देखेंगे कभी, ठीक है। आना दूसरा एग्जाम्पल देता हूँ। दृष्टः हरिः, हरिः दृष्टः, हरि का दर्शन किया। हरि के दर्शन के लिए कॉज क्या है? तो बोलते हैं पुण्येन दृष्टः हरिः। यदि पुण्य किया है तो पुण्य के द्वारा हरि देखा गया, है ना। तो पुण्येन दृष्टः हरिः, है कि नहीं। एक ही मिनट बचा है। अशिष्ट व्यवहारे दान प्रयोगे चतुर्थ्यर्थे तृतीया। यदि अशिष्ट व्यवहार है तो वहां दान क्रिया के योग में चतुर्थी होती है, लेकिन यदि व्यवहार अशिष्ट है तो वहां तृतीया करनी चाहिए, ऐसा नियम है।